अष्टाक्षरश्रीराममन्त्रस्तोत्रम् स सर्वम् सिद्धिमासाध्य ह्यन्ते रामपदं व्रजेत् चिन्तयेच्छेतसा नित्यम् श्रीरामशरणं मम विश्वस्य चात्मनो नित्यम् पारतन्त्र्यम् विचिन्त्य चिन्तयेच्छेतसा नित्यं श्रीराम शरणं मम अचिन्त्योऽपि शरीरादे स्वातन्त्रै विद्यते चिन्तयेच्छेतसा नित्यम् श्रीराम शरणं मम आत्माधारं स्वतन्त्रं च सर्वशक्तिं विचिन्त्य चिन्तयेच्छेतसा नित्यम् श्रीराम शरणं मम नित्यात्मगुणसंयुक्तो नित्यात्मतनुमण्डितः नित्यात्मकेलिनीरतः श्रीराम शरणं मम गुणलीलास्वरूपैश्च मितिर्यस्य न विद्यते अतो वाङ्मनसा वेद्यः श्रीराम शरणं मम कर्ता सर्वस्य जगतो भर्ता सर्वस्य सर्वगः आहर्ता कार्यजातस्य शरणं मम वासुदेवादिमूर्तीनां चतुर चतुर्णाम् कारणं परम् चतुर्विंशतिमूर्तीनां श्रीराम शरणं मम नित्यमुक्तजुनैर्जुष्टो निविष्टः परमे पदे पदम् परमभक्तानां श्रीराम शरणं मम महदादिस्वरूपेण संस्थितः प्राकृते पदे ब्रह्मादिदेवरूपैश्च श्रीराम श्रीरामशरणं मम मन्वादिनृपरूपेण श्रुतिमार्गम् भिभर्तियः यः प्राकृतस्वरूपेण श्रीराम श्रीरामशरणं मम ऋषिरूपेण ये देवो वन्यवृत्तिमपालयत् येऽन्तरात्म च सर्वेषाम् श्रीराम शरणं मम योऽसौ सर्वतनुः सर्वनाम सनातनः आस्तितः सर्वभावेषु श्रीराम शरणं मम बहिर्मत्स्यादिरूपेण सद्धर्ममनुपालयन् परिपातिजनान् दीनान् श्रीराम शरणं मम यश्चात्मानम् पृथक्कृत्य भावेन पुरुषोत्तमः अर्चायामास्तितो देवः श्रीराम शरणं मम अर्चावताररूपेण दर्शनस्पर्शनादिभिः दीनानुद्धरते योऽसौ श्रीराम शरणं मम कौशल्या शुक्तिसञ्जातो जानकी कण्ठभूषणः मुक्ताफलसमोऽसौ श्रीराम शरणं मम विश्वामित्रमकर्त्राता ताटकागतिदायकः अहल्या श्रीराम शरणं मम पिनाकभञ्जनः श्रीमान् जानकीप्रेमपालकः ज्ञप्रतापज्ञः श्रीराम शरणम् मम राज्याभिषेकसंहृष्टः कैकेयीवचनात्पुनः पितृदत्तवनक्रीडः श्रीराम शरणम् मम जटाचीरधरोधन्वी जानकी लक्ष्मणान्वितः चित्रकूटकृतावासः श्रीराम शरणं मम महापञ्चवटीलीला सञ्जातपरमोत्सवः दण्डकारण्यसञ्चारी श्रीराम खरदूषणविच्छेदि दुष्टराक्षसभञ्जनः हतशूर्पणखाशोभः श्रीराम शरणं मम मायामृगविभेत्ता च कृतसीतानुतापकृत् जानकी विरहाक्रोशी श्रीराम शरणं मम लक्ष्मणानुचरोधन्वि लोकयात्राविडम्बकृत् पम्पातीरकृतान्वेषः श्रीरामशरणं मम जटायुगतिदाता च कबन्दगतिदायकः हनुमत्कृतसाहित्य श्रीराम शरणं मम सुग्रीवराज्यतः श्रीशो वालिनी ग्रहकारकः अङ्गदाश्वासनकरः श्रीराम शरणं मम सीतान्वेषणनिर्मुक्ता हनुमत्प्रमुखव्रजः शरणं मम श्रीरामो तरितपातोधिर्बलनिर्धूतराक्षसः लङ्कादाहकरो धीरः श्रीराम शरणं मम रोषसम्बद्धपातो निर्लङ्काप्रासादरोधकः रावणादिप्रभेत्ता च श्रीराम शरणं मम जानकी जीवनत्राता विभीषणः समृद्धिदः पुष्पकारोहणासक्तः श्रीराम शरणं मम राज्यसिंहासनारूढः कौशल्यानन्दवर्धनः नाम निर्धूतनिरयः शरणं मम यज्ञकर्ता यज्ञभोक्ता यज्ञभर्ता महेश्वरः अयोध्यामुक्तिदः शास्ता श्रीराम शरणं मम प्रपठेद्यः शुभं स्तोत्रं मुच्येत भवबन्धनात् मन्त्रश्चाष्ठाक्षरो देव श्रीराम शरणं मम प्रपन्नः सर्वधर्मेभ्यो मामेकं शरणं गतः पठेन्निदं मम स्तोत्रं मुच्यते भवबन्धनात् इति बृहद्ब्रह्मसंहितान्तर्गत अष्टाक्षरश्रीराममन्त्रस्तोत्रम्